गुरुब्रह्मा गुरुविष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्मा तस्मै श्रीगुरुवे नमः। ॐ विश्वादिदेवा सवितर्दुरितानि परासुव यद्भद्रं तन्नासुव। ॐ शुक्लां विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ वागर्ताविव सम्प्रोक्तो वागर्तप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। आचमनीय। ॐ अमृतोपस्तरणमसि स्वाहा। अमृतापिदानमसि स्वाहा। ॐ सत्यं यशः श्रीर्मयि श्रीसहितां स्वाहा। ನೆಕ್ಸ್ಟ್ ಅಂಗಸ್ಪರ್ಶ ಅన్నమాట. ಅಂಗಸ್ಪರ್ಶವನ್ನು ಮಾಡೋದು. We are going to do ಅಂಗಸ್ಪರ್ಶ ನಾವು, ಲೈಕ್ this. ಓಂ ವಾಂಗ್ ಮೇ ಆಸೇಸ್ತೋ ನಸೋರ್ಮೇ ಪ್ರಾಣೋಸ್ತೋ ಅಕ್ಷೋರ್ಮೇ ಚಕ್ಷುರಸ್ತೋ ಕರ್ಣಯೋರ್ಮೇ ಶ್ರೋತುಮಸ್ತೋ ಬಾಹೋ ಮೇ ಬಲಮಸ್ತೋ ಓರ್ವೋರ್ಮೇ ಓಜಸ್ತೋ ಅರಿಷ್ಟಾನಿ ಮೇಂಗಾನಿ ತನುಸ್ತನ್ವಾ ಮೇ ಸಂತೋ. ಅಗ್ನಿ ಪ್ರಜ್ವಲ. ಓಂ ಭೂರ್ಭುವಃ ಸ್ವಃ. ಓಂ ಭೂರ್ಭುವಃ ಪೃಥಿವೀರಾವರಿಣ್ಯ ತಸ್ಯಾಸ್ತೆ ಪೃಥಿವೀ ದೇವಯಜನಿ ಪೃಷ್ಠೇऽಗ್ನಿಮನ್ನಮನ್ನಾದ್ಯಾಯತದೆ. ಅಗ್ನಿ ಪ್ರಜ್ವಲ ಡನ್. ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येण विष्टापूर्ते सगुं सुरेदामयञ्च अस्मिन् दत्ते उद्यत्तरस्मिन् विश्वे देवा यजमानस्य सेदता. Now we are putting cow dung cakes into Agnihotra. Next we are taking Savitus. ॐ अयन्त आत्मा जातवेदस्तेन ध्वस्तवर्धस्त चेद्धवर्धया चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेन समेधय स्वाहा। इदमग्ने जातवेदसे इदन्न मम। ॐ समिधाग्निं दुर्व्यसता उतोर्बोधयातातिथिम् अस्मिन् हव्या जुहोतना सुसमिद्धाय शोचषे कृतं तीव्रं जुहोतना अग्नये जातवेदसे इदन्न मम। ॐ त्वन्दासमिद्धिरङ्गिरसो वृतेन वर्धयामसि बृहोच्चोच अविष्टि स्वाहा। इदमग्नये जातवेदसे इदन्न मम. Now we are going to give five ahutis now. अयन्त यद्म आत्मा जातवेदस्तेन ध्वस्सवर्धचेद्धवर्धया चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेन समेधिय स्वाहा। इदमग्नये जातवेदसे इदन्न मम। ॐ अयन्त यद्म आत्मा जातवेदस्तेन ध्वस्सवर्धस्य चेद्धवर्धया चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेन समेधिय स्वाहा। इदमग्नये जातवेदसे इदन्न मम। ॐ अयन्त यद्म आत्मा जातवेदस्तेन ध्वस्ववर्धस्य चेद्धवर्धया चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेन समेधिय स्वाहा। इदमग्नये जातवेदसे इदन्न मम। ॐ अयन्त यद्म आत्मा जातवेदस्तेन ध्वस्ववर्धस्य चेद्धवर्धया चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेन समेधिय स्वाहा। इदमग्नये जातवेदसे इदन्न मम। ॐ अयन्त यद्म आत्मा जातवेदस्तेन ध्वस्ववर्धस्य चेद्धवर्धया चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेन समेधिय स्वाहा। इदमग्नये जातवेदसे इदन्न मम. Now जलप्रेषण. ॐ अदितेन मन्यस्व। ॐ हनुमतेन मन्यस्व। ॐ सरस्वतेन मन्यस्व। ॐ देवसविता प्रसूवा यज्ञपतिं भगाय दिव्यो गन्धर्वो केतुपो केतुर्न पुनात् वास्पतिर्वाचन्न स्वदतु। ॐ अग्नये स्वाहा। ॐ अग्नये नमः। ॐ उतवाहनाय नमः। ॐ उताशिने नमः। ॐ कृष्णवर्त्मने नमः। ॐ देवमुखाय नमः। ॐ सप्तजिह्वाय नमः। ॐ जातवेदसे नमः। ॐ जातवेदसे नमः। नेक्स्ट् स्वाहा। ॐ अग्नये स्वाहा। इदमग्नये जातवेदसे इदन्न मम। ॐ सोमाय स्वाहा। इदं सोमाय इदन्न मम। ॐ प्रजापतये स्वाहा। इदं प्रजापतये इदन्न मम। ॐ इन्द्राय स्वाहा। इदम् इन्द्राय इदन्न मम। ॐ सूर्यो ज्योतिर्ज्योतिः स्वाहा। ॐ सूर्यो वर्चो ज्योतिर्वर्च स्वाहा। ॐ ज्योतिः सूर्यो ज्योतिः स्वाहा। ॐ सजोर्ध्येवेन सवित्रा सजोषवयसेन्द्रभत्या जुषाणः सूर्यो वेतु स्वाहा। ॐ भूरग्नये प्राणाय स्वाहा। इदमग्नये प्राणाय इदन्न मम। ॐ वोर्वे अपानाय स्वाहा। इदं वायवे अपानाय इदन्न मम। ॐ स्वरादित्याय व्यानाय स्वाहा। इदमादित्याय व्यानाय इदन्न मम। ॐ भूर्भुवस्वरग्निवायुवादित्येभ्यः स्वाहा। इदमग्निवायुवादित्येभ्य इदन्न मम। ॐ आपो ज्योतिरसो अमृतं ब्रह्मा भूर्भुवस्वरं स्वाहा। ॐ यां वेदां देवगणपितरश्चोपासते तया मामग्ने वेदायाग्ने वेदाविनं कुरु स्वाहा। ॐ अग्ने नया सुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोत्यस्मज्जुहरणवेन भूयिष्ठान्ते नम उक्तिं विधेम स्वाहा। Gayatri mantra with 3 times we need to give ahuti. ॐ भूर्भुवस्वः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवस्वः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा। ॐ भूर्भुवस्वः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा। ॐ नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्वाहा। Next we are giving Purnahuti with dry grapes. This means what we can say it's important. We need to put some, we need to add some ghee into that, then we have to give Purnahuti. Purnahuti. Om Sarvam Vai Purnan Swaha. Next, Shanti mantras. Om Dhyau Shantirantarikshakum Shantihi Prithvi Shantirapah Shantiroshadayah Shantihi Vanaspatayah Shantirvishve Deva Shantir Brahma Shanti Sarvagam Shanti Shantireva Shanti Sama Shantiredihi. So Om Shanti Shanti Shantihi. This is very simplified way of Agnihotra. This will give a lot of energy. After doing Agnihotra, we should sit near to that Homa Kunda. We need to take that breath. It will give very good energy to the body. The cold effects, those cold effects and all will rid out from this. You will get a lot of good energy. We need to sit like this. We need to do meditation for at least 2 minutes like this. ಸರ್ವೇ ಜನ ಸುಖಿನೋ ಭವಂತು, ಸನ್ಮಂಗಳಾನಿ ಭವಂತು. ಎಲ್ಲರೂ ಮಾಡ್ತೀವಿ, everyone is going to do ಅಂತ I am praying. All the best. Thank you.